निर्विघ्नाटवे हव्यपाट् विघ्नव्यालकुलाभिमान गरुडो विघ्ने भपंसाननः विघ्नातुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्पाडव विघ्नाघोघघनप्रसन्न नाङ्गत्वेन आधारशिलास्थापन पूजनाख्यं कर्म करिष्ये। मुदैति सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्य सिद्धेश्वर पादुकाभ्यो नमोऽस्तु लक्ष्मीपति पादुकाभ्यः श्री सद्गुरु चरणारविन्दाभ्यां नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः।